हरिः ओं मानो भद्राः क्रतवो जन्तु विश्वतो धब्धासो अपरितास उद्भिदः देवानो यथा सदमिद्विधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रासु मतिर्यो यतां देवानां गुरातिरभिनो निवततां मा देवानागुंसमुपसे देवा वयं देवाना आयुः प्रतिरन्तु देवसे तन्भूर्भयानि विदाहो महे वयं मित्रमदतिं दक्षमश्रीधम्मा अर्घमनं वरुणकुं सोममस्मिना सरस्वती नः सुभगामयस्करतो तन्नो भातो मयो भुपातु तन्माता पृथिवी तद्विता यो हो तद्रावाणः सोमसुतो मयो भुवतस्मिनाश्रयोतां कृष्णायो वम्मातमे सानं जगतसुरसंयञ्जेन वामवसे हो महे वयं भगवुर्खानो जाता वेदसामसत्कृते रक्षिता पायुरदतः स्वस्तये स्वस्तिन इन्द्रो विदस्रवाः स्वस्तिनोखा विश्ववेदाः स्वस्तिनस्तार्क्ष्यो अरिष्टनेमिः स्वस्तिनो बृहस्पतिर्दधातु बृहस्पतिर्मरुतः निष्टिमातरः शुभङ्गावानो विदधे भुजगणः अग्निदेवामनवः सूरचक्षुषो विश्वेनो देवा अवसागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जत्राः स्थिरैरङ्गैर्जुषुवागुंसरो विप्रसेमहि देवहितं यदायुः सतमिन्दुसरतो अन्तिदेवाय द्रादशग्राजरसन्तनो नमः पुत्रासो चक्रपितरो भवन्ति मानो मध्यारे लिखतायुर्गन्तो आदित्यो रविभिरन्तरिक्षमदितिर्माता स्वपिता सपुत्रः विश्वे देवा आदितिः पञ्चजना आदितिर्जातमदितिर्जनिर्ब्रह्माद्योः शान्तिरन्तरिक्षगुं शान्तिः प्रणवे शान्तिरापः शान्तिरोगधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समेहसे ततो नो अभयं गुरु शरणः गुरुप्रदातो भयन्नः वसुभ्यः गणानान्त्वा गणपतिगुं हवामहे प्रियानान्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे वसु मम आहमजानि कृपधमत्वमजासि कृपधम्मा अम्बे अम्बिके मालिके नमालयति कचन ससुसुभगः सुमतिकाम्बे नवासनिम्मा श्रीचते श्रेष्ठवत्या वहोराधे पारस्वेन शतानि रूपवसिनो भ्रातं मारिशान्तिकानां मुम्बैकान सर्वलोकं मयिकान स्वानि देव सरितदुरितानि परासुवारे भद्रान्तन्ना सुवा